नमो भगवते वासुदेवाय। राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे रमतयन्मूलः कर्मबन्धः पराभवः। न नूनं मुक्तसङ्गानां तादृशानां द्विजऋषभा गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति। महतां खलु विप्रर्षे उत्तमश्लोकपादयोः छायानिर्वृतचित्तानां न कुटुम्बे स्पृहामतिः। संशयोऽयं महान् ब्रह्मन् दारागारसुतादिषु सक्तस्य यत्सिद्धिरभूत् कृष्णे च मतिरच्युता। श्रीशुक उवाच बाढमुक्तं भगवत उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आवेशितचेतसो भागवत परमहंसदयितकथां किञ्चिदन्तरायविहतां स्वां शिवतमां पदवीन्न प्रायेण हिन्वन्ति। यर्हि वावः राजन् स राजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवयाञ्जसावगतपरमार्थसतत्वो ब्रह्मसत्रेण दीक्षिष्यमाणो वनितलपरिपालनायां नातप्रवरगुणगणैकान्तभाजनतया। स्वपित्रोपामन्त्रितो भगवति वासुदेव एवाव्यवधानसमाधियोगेन समावेशितसकलकारकक्रियाकलापो नैवाभ्यनन्दद्यद्यपि तदप्रत्याम्नातव्यं तदधिकरण आत्मनोऽन्यस्मादसतोऽपि पराभवमन्वीक्षमाणः। अथः भगवानादिदेव एतस्य गुणविसर्गस्य परिबृंहणानुध्यानव्यवसितसकलजगदभिप्राय आत्मयोनिरखिलनिगमनिजगणपरिवेष्टितस्वभवनादवततार। स तत्र तत्र गगनतल उडुपतिरिव विमानावलिभिरनुपथममरपरिवृढैरभिपूज्यमानः पथि पथि च वरोधशः सिद्धगन्धर्वसाध्यचारणमुनिगणैरुपगीयमानो गन्धमादनद्रोणीमवभासयन्नुपससर्प। तत्र ह वा एनं देवर्षिर्हंसयानेन पितरं भगवन्तं हिरण्यगर्भमुपलभमानः सहसैवोत्थायार्हणेन सह पिता पुत्राभ्यामवहिताञ्जलिरुपतस्थे। भगवानपि भारत तदुपनीतार्हणः सूक्तवाकेनातितरामुदितगुणगणावतारसुजयः प्रियव्रतमादिपुरुषस्तं सदयः सावलोकयिति होवाच। श्रीभगवानुवाच निबोधता तेदमृतं ब्रवीमिमासूजितुं देवमर्हस्य प्रमेयम्। वयं भवस्ते तत एष महर्षिर्वहाम सर्वे विवशायस्य दिष्टम्। न तस्य कश्चित्तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतस्वतो वा कृतं विहन्तुं तनुभृद्विभूयात्। भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोगमव्यक्तदिष्टं जनताङ्गधत्ते। यद्वाचितन्त्यां गुणकर्मदामभिः सुदुस्तरैर्वत्स वयं सुयोजिताः सर्वे वहामो बलिमीश्वराय प्रोतानसीवद्विपदे चतुष्पदः। ईशाभिसृष्टं ह्यवरुन्ध्महेऽङ्गदुःखं सुखं वा गुणकर्मसङ्गात् आस्थाय तत्तद्यदयुङ्क्तनाथश्चक्षुष्मतान्धा इव नीयमानाः। मुक्तोऽपि तावद्बिभ्र्यात् स्वदेहमारब्धमश्नन्नभिमानशून्यः
यथानुभूतं प्रतियातनिद्रः किन्त्वन्यदेहाय गुणान्न वृङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्याद्यतः स आस्ते सह षट्सपत्नः जितेन्द्रियस्यात्मरतेर्बुधस्य गृहाश्रमः किन्नु करोत्यवद्यम् यः षट्सपत्नान् विजिगीषमाणो गृहेषु निर्विश्य जतेत पूर्वम् अत्येति दुर्गाश्रितवूर्जितारेन् क्षीणेषु कामं विचरेद्विपश्चित् त्वं त्वब्जनाभाङ्घ्रिसरोजकोशदुर्गाश्रितो निर्जितषट्सपत्नः भुङ्क्ष्वेह भोगान् पुरुषातिदिष्टान् विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतस्त्रिभुवनगुरोरनुशासनमात्मनो लघुतयावनतशिरोधरो बाढमिति स बहुमानमुवाह। भगवानपि मनुना यथावदुपकल्पितापचितिः प्रियव्रतनारदयोरविषममभिसमीक्षमाणयोः आत्मसमवस्थानमवाङ्मनसंक्षयमव्यवहृतं प्रवर्तयन्नगमत्। मनुरपि परेणैवं प्रतिसन्धितमनोरथः सुरर्षिवरानुमतेनात्मजमखिलधरामण्डलस्थितिगुप्तय आस्थाप्य स्वयमतिविषमविषयविषजलाशयाशाया उपरराम। इति हवावस जगतीपतिरीश्वरेच्छयाधिनिवेशितकर्माधिकारः अखिलजगद्बन्धध्वंसनपरानुभावस्य भगवत आदिपुरुषस्याङ्घ्रियुगलानवरतध्यानानुभावेन परिरन्धितकषायाशयो वदातोऽपि मानवर्धनो महतां महीतलमनुशशास। अथ च दुहितरं प्रजापतेर्विश्वकर्मण उपयेमे बर्हिष्मतीन्नाम तस्यामुहवाव। आत्मजानात्मसमानशीलगुणकर्मरूपवीर्योदारान्दश भावयां बभूव कन्याञ्च यवीयसे मूर्जस्वतीन्नाम। आग्नेध्रेद्मजिह्वयज्ञबाहुमहावीरहिरण्यरेतो घृतपृष्ठसवनमेधातिथिवीतिहोत्रकवय इति सर्व एवाग्निनामानः। एतेषां कविर्महावीरः सवन इति त्रय आसन्नोर्ध्वरेतसस्त आत्मविद्यायामर्भभावादारभ्य कृतपरिचयाः पारमहंस्यमेवाश्रममभजन्। तस्मिन्नुहवा उपशमशीलाः परमर्षयः सकलजीवनिकाया वासस्य भगवतो वासुदेवस्य भीतानां शरणभूतस्य श्रीमच्चरणारविन्दाविरतस्मरणाविगलितपरमभक्तियोगानुभावेन परिभावितान्तर्हृदयाधिगते भगवति सर्वेषां भूतानामात्मभूते प्रत्यगात्मन्येवात्मनः तादात्म्यमविशेषेण समीयुः। अन्यस्यामपि जायायां त्रयः पुत्रा आसन्नुत्तमस्तामसो रैवत इति मन्वन्तराधिपतयः। एवमुपशमायनेषु स्वतनयेष्वथ जगतीपतिर्जगतीमर्बुदान्येकादश परिवत्सराणामव्याहताखिलपुरुषकारसारसंहृतदोर्दण्डयुगलापीडितमौर्वीगुणस्तनितविरमितधर्मप्रतिपक्षो बर्हिष्मत्याश्चानुदिनमेधमानप्रमोदप्रसरण यौषिण्यव्रीडा प्रमुषितहासावलोकरुचिरक्ष्वेल्यादिभिः पराभूयमान इवानवबुध्यमान इव महामना बुभुजे। यावदवभासयति सुरगिरिमनुपरिक्रामन् भगवानादित्यो वसुधातलमर्धेनैव
प्रतपत्यर्थेनावच्छादयति तदा हि भगवदुपासनोपचितातिपुरुषप्रभावस्तदनभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्तकृत्वस्तरणिमनुपर्यक्रामद्वितीय इव पतङ्गः ये वा उहतद्रथचरणनेमिकृतपरिखातास्ते सप्त सिन्धव आसन् यत एव कृताः सप्त भुवोद्वीपाः जम्बूप्लक्षशाल्मलिकुशक्रौञ्च शाकपुष्करसंज्ञास्तेषां परिमाणम् पूर्वस्मादुत्तर उत्तरो यथासङ्ख्यम् द्विगुणमानेन बहिः समन्तत उपक्लृप्ताः क्षारोदेक्षुरसोदसुरोदघृतोदक्षीरोदधिमण्डोदशुद्धोदाः सप्तजलधयः सप्तद्वीपपरिखा इवाभ्यन्तरद्वीपसमाना एकैकस्येन यथानुपूर्वं सप्तस्वपि बहिर्द्वीपेषु पृथक् परित उपकल्पितास्तेषु जम्वादिषु बर्हिष्मतीपतिरनुव्रतानात्मजानाग्निध्रेद्मजिह्व यज्ञबाहुहिरण्यरेतो घृतपृष्ठमेधातिथिवीतिहोत्रसंज्ञान् यथासङ्ख्येनैकैकस्मिन्नेकमेवाधिपतिं विदधे दुहितरञ्चोर्जस्वतीन्नामोशनसे प्रायच्छद्यस्यामासीद्देवयानी नाम काव्यसुता नैवं विधः पुरुषकार उरुक्रमस्य पुंसान्तदङ्घ्रिरजसाजितषड्गुणानां चित्रं विदूरविगतः सकृदा दधीत यन्नामधेयमधुना स जहाति बन्धम् स एवमपरिमितबलपराक्रम एकदा तु देवर्षिचरणानुशयनानुपतितगुणविसर्गसंसर्गेणानिर्वृतमिवात्मानं मन्यमान आत्मनिर्वेद इदमाह अहो असाध्वनुष्ठितं यदभिनिवेशितोऽहमिन्द्रियैरविद्यारचित विषमविषयान्धकूपे तदलमलममुष्यावनिताया विनोदमृगम् मान् धिग्धिगिति गर्हयाञ्चकार परदेवताप्रसादाधिगतात्मप्रत्यवमर्शेनानुप्रवृत्तेभ्यः पुत्रेभ्य इमां यथादायं विभज्य भुक्तभोगाञ्च महिषेऽमृतकमिव सह महाविभूतिमपहाय स्वयं निहितनिर्वेदो हृदि गृहीतहरिविहारानुभावो भगवतो नारदस्य पदवीं पुनरेवानुससार तस्य हवा एते श्लोकाः प्रियव्रतकृतं कर्म को नु कुर्याद्विनेश्वरम् यो नेमिनिं नैरकरोच्छायां घ्नन् सप्तवारिधीन् भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः सीमा च भूतनिर्वृत्यै द्वीपे द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोगजम् यश्चक्रे निरयौपम्यं पुरुषानुजनप्रियः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतविजये प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।